श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजास्वद्वीपि पञ्चास्यात् तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकले तव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्री अष्टलक्ष्मी स्तुतिः रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम् पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम् न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम् नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम् सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम् अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत् सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरम्
दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः सस्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिताकवचं सम्पूर्णम् श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्
श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात्साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरम् दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजास्वद्वीपि पञ्चास्यात् तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्री अष्टलक्ष्मी स्तुतिः रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम् पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम् न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तानलक्ष्मीं देवीं नमाम्यहम् नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम् सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम् अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत् सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरम्
दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिताकवचं सम्पूर्णम् श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्
श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजास्वद्वीपि पञ्चास्यात् तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे चोत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्ये स्वान्विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्री अष्टलक्ष्मी स्तुतिः रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम् पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम् न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तानलक्ष्मीं देवीं नमाम्यहम् नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम् सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम् अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत् सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरम्
दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं। तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता ततः। माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी। पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा। पलयत्वनिसंचित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः। तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि। रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः। भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान्। द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः। असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकम्। कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत्कवचं प्रोक्तं ललितायाः शुभावहम्। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमनुपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां। तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम्। ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं। मनसः काममाकुतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे। निचदेवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। तां मावह जातवेदो लक्ष्मीमनुपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेत्।
श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीं अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः सस्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रहा पलयत्वनिसंचित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्ये स्वान्विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्री अष्टलक्ष्मी स्तुतिः रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम् पृथिवीगर्भसमुद्भिन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम् न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम् नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम् सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम् अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत् सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरम्
दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रह पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिताकवचं सम्पूर्णम् श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितव समे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्ये स्वान्विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्
श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीं अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा। कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा। नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी। महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता। ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी। अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला। देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रह पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु। कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा। असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति। नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजास्वद्वीपि पञ्चास्यात् तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः। इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्री अष्टलक्ष्मी स्तुतिः रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम् धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम् पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम् न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तानलक्ष्मीं देवीं नमाम्यहम् नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम् नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम् सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम् अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम् दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत् सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं
दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रह पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्थैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात्तार्क्ष्यारूढाखिलायुधाः असंख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी श्रीललिताकवचं सम्पूर्णम् श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्चामणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्
श्री अष्टलक्ष्मी स्तुतिः। रथमध्यामश्वपूर्वां गजनादप्रबोधिनीं साम्राज्यदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथिवीगर्भसमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्यं न च क्रोधो न भीतिर्न च भेदधीः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रपौत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ती च सन्तानलक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीम् अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यं वरलक्ष्मीं ददाति या प्रसन्नां स्त्रैणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजयलक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहारस्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मीस्तुतेर्भवेत्। अष्टलक्ष्मी स्तुतिः सम्पूर्णम्। श्रीललिताकवचं सनत्कुमार उवाच अथ ते कवचं देव्या वक्षे नवरतात्मकं येन देवासुरनरजयी स्यात् साधकः सदा सर्वतः सर्वदात्मानं ललिता पातु सर्वगा कामेशी पुरतः पातु भगमाली त्वनन्तरं दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौडपीं तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी महावज्रेश्वरी नित्या वायव्ये मां सदावतु वामपार्श्वं सदा पातु इति मे ललिता ततः माहेश्वरी दिशं पातु त्वरितं सिद्धदायिनी पातु मामूर्ध्वतः शश्वद्देवताकुलसुन्दरी अधो नीलपताकाख्या विजया सर्वतश्च मां करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला देहेन्द्रियमनः प्राणान् ज्वालामालिनि विग्रह पलयत्वनिशं चित्ता चित्तं मे सर्वदावतु कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा स्तैमित्याच्च सदा पातु प्रेरयन्त्यः शुभं प्रति नित्याः षोडश मां पातु गजारूढाः स्वशक्तिभिः तथा हयसमारूढाः पातु मां सर्वतः सदा सिंहारूढास्तथा पातु पातु ऋक्षगता अपि रथारूढाश्च मां पातु सर्वतः सर्वदा रणे तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः भूतगाः सर्वगाः पातु पातु देव्यश्च सर्वदा भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान् द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम गजास्वद्वीपि पञ्चास्यात् तार्क्ष्यारूढाखिलायुधाः असङ्ख्याः शक्तयो देव्यः पातु मां सर्वतः सदा सायं प्रातर्जपन्नित्या कवचं सर्वरक्षकं कदाचिन्नाशुभं पश्येत् सर्वदानन्दमास्थितः इत्येतत् कवचं प्रोक्तं ललितायाः शुभावहं यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। श्रीललिताकवचं सम्पूर्णम्। श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद्मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि शम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्येष्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्।